रिकार्डिंग मम समीपे अस्ति वा? अस्तु। आम्, भवान् होस्ट् अस्ति, इदानीं अरे, कृतवान्। अधुना कृतवान् भवान्, विलम्बः जातः। कृतवान्? आं, प्रारब्धम्? प्रारब्धम्। अस्तु, धन्यवादः। सः खादति, सः किं करोति? सः खादति। कविता महोदय वदतु। सः लिखति, सः किं करोति? स्मिता भगिनी, स्मिता भगिनी अनम्यूट करोतु। करोमि, इतः करोमि। स्मिता भगिनी वदतु। न न, भवती अनम्यूट करोतु। भवती अनम्यूट करोतु स्वयं। तावत् अन्यः। सः किं करोति? सः लिखति। उत्तम, अग्रे। सः किं करोति? सः धावति। धावति, सः किं करोति? सः धावति। उत्तम। सः पीबति, सः किं करोति? सः पीबति। उत्तम। नरेंद्र कुमार महोदय अनम्यूट करोतु आत्मानं। नरेंद्र महोदय, लॉकडाउन उद्घाटयतु। नरेंद्र महोदय वदतु। कृपया सा पठति, सा किं करोति? सा पठति, सा पठति। अहं पठामि, अहं किं करोमि? अहं पठामि। उत्तमः। भवान् धावतु, कः धावतु? भवान् धावतु। पश्यतु, चित्रमपि पश्यन्तु सर्वे। अहं धावामि। सः धावति। सः धावति, अहं धावामि। उत्तम। अग्रे चंद्रकांत महोदय। कविता नाइक, कविता भगिनी। नरेंद्र महोदय अनम्यूट करोतु। कविता भगिनी म्यूट। सः धावति। भवान् लिखतु, भवान् किं करोतु? भवान् लिखतु। अनम्यूट करोतु। कविता नाइक भगिनी। सा उक्तवती अधुना। कविता नाइक महोदय उक्तवती अधुना। उक्तवती? आमाम्, अधुना दिलीप महोदय अस्ति। दिलीप महोदय। अहं, भवान् वदतु, कः वदिष्यति? अहं लिखामि, अहं किं करोमि? अहं लिखामि। लिखामि। भवान् किं करोतु? भवान् गायतु। भवान् गायतु। अहं गायामि, अहं किं करोमि? अहं गायामि। अहं गायामि। हसतु, भवान् हसतु, कः हसतु? भवान् हसतु। अहं हसामि, अहं किं करोमि? अहं हसामि। उत्तम। अन्यान्। अग्रे दिलीप महोदय, दिलीप थोबले महोदय, कृपया वदतु अग्रिमवाक्यानि। अहं हसामि। उत्तमम्। अहं हसामि। उत्तमः। अग्रे। पृष्ठं परिवर्तयतु महोदय, स्क्रीन्। यस्य क्रमः न आगतः, अंकित जैन महोदय अनम्यूट करोतु। भवान् खादतु। भवान् खादतु। अरे राजेश महोदय। आम्। राजेश महोदय। आमां, वदतु महोदय। समय नास्ति, अग्रे चलामः शीघ्रम्। आमाम्, अग्रे चलतु।
अत्र कस्यचित् प्रश्नः आगच्छति मित्रमिति शब्दः नपुंसकलिङ्गः। अहम् अत्र आन्सर् दत्तवान् अस्मि चेट् मध्ये। आम्, मित्रशब्दः नित्य नपुंसकलिङ्गः। पुरुषः अपि मित्रं, महिला अपि मित्रम्। अपि च आतपः कः इति एकः प्रश्नः अस्ति आयन जैन महोदयस्य। आतपः इत्युक्ते धूप, सूर्य की जो धूप होती है, तेज धूप, उसको आतपः बोलते, गर्मी धूप को। अन्य अपि कोऽपि प्रष्टुम् इच्छति तर्हि तत्र चैट् बाक्स् मध्ये स्थापयितुं शक्नोति, किमपि प्रष्टुम् इच्छति उत्तराणि अपि। वर्धताम्। इदानीं वयं साक्षात् कृत्वा बोधयामः क्रियापदम्। भवान् खादतु, भवान् वदतु अहं खादामि, भवान् खादतु, अहं खादामि, भवान् लिखतु, अहं लिखामि, भवान् क्रीडतु, अहं क्रीडामि। हाँ, दिलीप महोदय, हसतु, अहं हसामि। एकं भवान् महोदय भवान् एव चालयतु, भवान् चलतु, अहं चलामि, भवान् गच्छतु, अहम गच्छामि। सर्वे स्व स्व स्थाने वदन्तु। अपना माइक बंद है, फिर भी आप बोलिए, वहां प्रैक्टिस कीजिए। आपके प्रतिनिधि के रूप में मैं यहाँ माइक से बोल रहा हूँ, मेरे साथ आप भी अपने अपने शब्द। भवान् पीबतु, अहम पिबामि, भवान् लिखतु, अहम लिखामि, अस्तु, भवान् क्रीडतु, अहम क्रीडामि, भवान् हसतु, अहम हसामि, भवान् नृत्यतु, अहम नृत्यामि। उत्तमम्। इदानीं संख्या वदामः। एकम् अनुगयन्तु, सर्वे सर्वे अनुगयन्तु स्वस्वस्थाने। एकम्, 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 द्वे, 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 त्रीणि, चत्वारि, चत्वारि, पञ्च, पञ्च, षट्, षट्, सप्त, सप्त, अष्ट, अष्ट, नव, नव, दश, दश। पुनः एकवारम् एकतः 10 पर्यन्तं वदामः। पुनरेकवारं भवन्तः, भवान् वदतु। अहं वदामि, भवान् अनुवदतु। अधुना भवन्तः सर्वे लोकेश महोदयेन सह अनुवदन्तु। एकम्, एकम्, द्वे, द्वे, त्रीणि, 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 चत्वारि, चत्वारि, पञ्च, पञ्च, एकं द्वे त्रीणि, एकं, द्वे, त्रीणि, एकं द्वे त्रीणि, एकं, द्वे, त्रीणि, चत्वारि, पञ्च, चत्वारि, पञ्च, षट्, षट्, सप्त, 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 अष्ट, अष्ट, षट्, षट्, सप्त, सप्त, अष्ट, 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 अष्ट। हाँ, आपको ध्यान देना बोलते समय अष्ट में ट आधा नहीं है, षट का ट आधा है। सप्त, अष्ट, नव, नव नास्ति, नव, व पूर्ण अस्ति, नव, दश,
धातु एकम द्वे त्रीणि अग्रे चलामः एकं द्वे त्रीणि चत्वारि पञ्च षट् चत्वारि पञ्च षट् सप्त अष्ट नव दश सप्त एतावदेव अष्ट पर्याप्तम्। नव दश एकादश द्वादश कारयितुं घटी कृते उपयोगी भवति सत्यं स्वागतम् एकं द्वे त्रीणि चत्वारि पञ्च षट् सप्त अष्ट नव दश एकादश द्वादश त्रयोदश चतुर्दश पञ्चदश षोडश सप्तदश अष्टादश नवदश विंशति अस्तु एतावत् पर्यन्तम् इदानीं वयं घटीं पठामः समयः घटी दृश्यते आम् दृश्यते दृश्यते खलु सर्वं दृश्यते त्रिवादनं कः समयः पुनः एकवारम् अहं किञ्चित् न श्रुतवान् बहिः पक्षे गतवान् दृश्यते खलु आमाम् त्रिवादनं कः समयः त्रिवादनम् उत्तमः चतुर्वादनं कः समयः चतुर्वादनम् उत्तमः चतुर्वादनम् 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 पञ्चवादनं कः समयः पञ्चवादनम् स्वस्वस्थाने वदामः वयं द्विवारं वदामः एकं शब्दं द्विवारं पञ्चवादनम् कः समयः षट्वादनं कः समयः षट्वादनम् कः समयः षट्वादनम् षट्वादनं सप्तवादनं कः समयः सप्तवादनम् उत्तमः अष्टवादनं कः समयः अष्टवादनम् उत्तमः कः समयः अष्टवादनम् अष्टवादनम् इदानीं नववादनं कः समयः नववादनम् उत्तमः दशवादनं कः दशवादनम् उत्तमः एकादशवादनं कः समयः एकादशवादनम् द्वादशवादनं कः समयः द्वादशवादनम् उत्तमः कः समयः एकवादनम् कः समयः एकवादनम्
द्विवादनम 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 त्रिवादनम त्रिवादनम चतुर्वादनम। चतुर्वादनम। अस्तु अत्रैव विरमामः। श्वः स्वीकुर्मः अग्रिमः। एकवारं केवलं पुनः स्मारणं कारयामि। एकवादनम द्विवादनम सर्वे वदन्तु। द्विवादनम त्रिवादनम चतुर्वादनम। एकतः चतुर्पर्यन्तं संख्या मध्ये भेदः अस्ति। एकं वादनं द्वे वादनं त्रीणि वादनं चत्वारि वादनं नास्ति। एकवादनं द्वि संख्या मध्ये द्वे अत्र द्वि द्विवादनं त्रीणि अत्र त्रिवादनं चतुर्वादनम्। अग्रे संख्या समाना अस्ति। पंचवादनं षट् इति संख्यां वयं षट् वदामः। वादनेन सह ट अपि चलति, ड वदति चेत् इतोपि उत्तमं। षड् वादनं षट् वदन्ति तदापि चलति, षड् वदन्ति इतोपि उत्तमम्। षड्वादनं वदन्तु एकवारं। षड्वादनं। प्रश्न उपस्थापयन्तु कुत्रापि। कः समयः? घटिं पश्यन्ति वा? घटिं पश्यन्ति वा? कः समयः? अहम् इतः स्वीकृतिं ददामि। लक्ष्मीनारायण महोदय वदति वा? लक्ष्मीनारायण महोदय वदतु कृपया। कः समयः महोदय? घटिं दर्शयति। चतुर्वादनम्। उत्तमं, चतुर्वादनं। लिपिका बाग महोदय अस्ति। प्रातः आसीत् अत्र अस्माभिः सह, मध्ये किञ्चित् आकस्मिक मीटिंग कारणेन गतवती आसीत् सूचयित्वा। लिपिका बाग महोदय कः समयः घटिं कृपया वदतु। सर घड़ी तो दिख नहीं रही। घड़ी महोदय दर्शयति, लोकेश महोदय दर्शयति। अस्तु अहं दर्शयामि। पश्यतु भगिनी। हाँ, पंचवादनम्। उत्तमं, पंचवादनं। कः समयः? पंचवादनं। पंचवादनम्। श्याम सुंदर शर्मा महोदय भवान् वदति वा? श्याम सुंदर शर्मा महोदय अनम्यूट कृत्वा वदतु कृपया। जी लोकेश महोदय दर्शयति। लोकेश महोदय दर्शयति। अस्तु अहं दर्शयामि। मम घटिं दृष्ट्वा वदति महोदय। चिन्ता मास्तु। कः समयः? अस्तु, रजत जैन महोदय अस्ति अस्माभिः सह। कृपया अनम्यूट करोतु रजत महोदय। श्याम सुंदर महोदयस्य संपर्कः न जायते, तत्र कदाचित् समस्या अस्ति, नेटवर्क समस्या। रजत षड्वादनम्। श्याम सुंदर महोदय वदति षड्वादनं। रजत महोदय भवतः कृते अग्रिमः प्रश्नः। इदानीं कः समयः? सप्तवादनम्। अष्टवादनम्। उत्तमम्। अष्टवादनम्। नयनी महोदय अस्ति। नयनी महोदय भवती वदति वा कृपया? यस्य क्रमाङ्कः न आगतः सः हैंड राइज इति ऑप्शन अस्ति। कृपया हस्तम् उपरि कृत्वा वदतु, तर्हि अहं सर्वेभ्यः अवसरं ददामि। आपको एक एक वाक्य तो बोलना ही है। आम्। नयनी महोदय वदतु कृपया। नववादनम्। लोकेश महोदय किञ्चित् घटिं समीपे करोतु, स्क्रीन समीपे उपरि करोतु। वयं भवन्तं न पश्यामः, चलिष्यति, घटिं पश्यामः। पर्याप्तम्। सप्तवादनम्। नववादनम्। लोकेश महोदय दृश्यते वा तत्र सर्वान्? नववादनम्। नववादनं दृश्यते। उत्तमम्। अग्रे अस्ति मधु जैन महोदय। कः समयः?
मधु जैन महोदय भवती वदति वा? 10:00 10:00 उत्तमम्। अग्रे अस्ति प्रश्नः, ममता महोदय आसीत्, अत्र कुत्र गतवती? ममता महोदय, नितिन मेहता महोदय, भवान् न उक्तवान् एकमपि वाक्यं, प्रयत्नं करोति वा? नितिन मेहता महोदय। हाँ जी, वो घड़ी नहीं दिख रही है। हाँ, अस्तु, अहं दर्शयामि घटीं। कः समयः? 11:11 उत्तमम् उत्तमम्। कविता लग्ते महोदय वक्तुम् इच्छति? सत्यं खलु, भवान् तत्र प्रश्नं करोति, भवतः एव घटी स्यात्। सत्यं सत्यम्, एवं सम्यक् भवति। आमामां सत्यम्। अस्तु, कविता लग्ते भवतः हस्ते घटी स्यात्। सत्यं सत्यं। कविता महोदय भवती वदतु, कविता लग्ते महोदय, कः समयः? 7:00 समयः। उत्तमम्। ममता जैन महोदय, अग्रिमः प्रश्नः भवत्याः कृते, कृपया वदतु। कः समयः? अनम्यूट करोतु ममता जैन महोदय, अनम्यूट कृत्वा वदतु। अनम्यूट करके स्पीकर पे यस कीजिए, अहम इतना रिक्वेस्ट प्रेषयामि। वादनम। हाँ, पुनः 12:00 उत्तमं। मधु जैन, मधु भगिनी अस्ति, मधु जैन। उत्तम। कः समयः? श्रूयते? मधु भगिनी, मधु जी श्रूयते वा? अस्ति वा नास्ति? न शृणोति प्रायः। मधु जैन अस्ति स्यात्। एक सेटिंग तर्हि पश्यामि। मधु भगिनी श्रूयते? सा प्रयत्नं करोति, प्रायः सम्पर्कः न जायते। वदति। कः समयः? अस्तु, अत्र स्वाति जैन महोदय अस्ति। स्वाति महोदय, भवती वदति वा कः समयः? अनम्यूट करोतु स्वाति जैन महोदय। 3:00 उत्तमम्। सौम्या महोदय, भवती न उक्तवती, भवत्याः कृते प्रश्नः अस्ति, कः समयः? 3:00 3:00 उत्तमम् उत्तमम्। 3:00 रश्मि देवलसी महोदय, कः समयः? 4:00 उत्तमम्, पर्याप्तं। 4:00 समयस्य ज्ञानमेतत् समाप्तम्। एकवारं पुनरावर्तनं कुर्मः। समयः समाप्तिं प्रति गच्छति, अतः लोकेश महोदयं निवेदयामि, कृपया सारांशं करोतु। एकवारं समयस्य स्मरणं कृत्वा त्यजामः। 1:00, 2:00, 3:00, 4:00, पुनः 1:00, 2:00, 3:00, 4:00। 5 निमेषेषु समाप्ता भविष्यति मीटिंग। 5:00, 6:00। एक निमेषः, मीटिंग समाप्ता भविष्यति, निमेषद्वयम् अवशिष्टं। पुनः भवन्तः सर्वे स्वकीय पुस्तके लिखन्तु। 5:00 पुस्तके सर्वे लिखन्तु। 5:00 श्वः पुनः 8:30 प्राप्स्यामः। प्रातः 8:30, सायं 7 तः 8 पर्यन्तम्। 1 घण्टा प्रातः, 1 घण्टा सायं। दिवसे 2 घण्टात्मकः एषः अस्माकं वर्गः अस्ति। प्रातः यत् पठामः तस्मात् अग्रे सायं, सायं पठामः तस्मात् अग्रे अग्रिमदिने। 10 दिन 2 घंटे का शिविर होता है, तो उसी हिसाब से 1 घंटा सुबह 1 घंटा शाम। वदतु। जातम्। अब भवतां किमपि आप लोगों का इनको अनम्यूट कर दो, इनका कोई प्रश्न हो, कोई शंका समाधान हो, अपन चर्चा कर लें 2 मिनट के लिए। ठीक।
अनम्यूट कर्तुं शक्नुवन्ति। इतः स्वीकृतिः अस्ति एकैकः वदतु। ऐसा ना हो कि लॉकडाउन खोलते ही सब भीड़ टूट पड़े बाजार में और सोशल डिस्टेंसिंग की क्या हो मेरा एक डाउट है। हाँ वदतु। मेरा एक डाउट है। हाँ वदतु। ये जो पति पत्नी का जो श्लोक था उसमें राधाया पति कृष्णा नास्ति, आपने अस्ति बोला, वो नास्ति है। राधाया पति कृष्णा नास्ति। अनम्यूट करोतु लोकेश महोदय, अनम्यूट करोतु। तत्र किम् अस्ति, राधाया पति कृष्णः नास्ति इति व्यवहारिक रूपेण वर्तते, परन्तु यत्र कुत्रापि यदि साक्षात्कारः भवति, उत्तम संबंधः अस्ति, यत्र कुत्रापि संपूर्ण जगति कस्य प्रसिद्धिः अस्ति चेत् राधा कृष्णस्य एव वर्तते। रुक्मणी सत्यभामा अन्या एका रुक्मणी सत्यभामा तस्या तृतीया नाम विस्मरामि, परन्तु राधायाः अधिकः प्रसारितः अस्ति, प्रचलितः अस्ति। सत्यम् उक्तवान् महोदय, साधु। ठीक है। अन्य प्रश्नः? पिता या फिर पिता। पिता इति शब्दः ऋकारान्तः अस्ति, पिता, अतः पिताः न भवति, पिता। पितृशब्दः तत्र मूलशब्दः, मातृ पितृ, तस्य स्थाने जनकः अम्बा जननी इति शब्दस्य प्रयोगं कर्तुं शक्नुमः। समयः न्यूनः अस्ति, अति अनिवार्य प्रश्नं पृच्छामः। मम अपि प्रश्नम् अस्ति। लता महोदय पृच्छति। कौन वा मतलब कितने, कितने बजे कि कौन? कह अर्थात कौन, कदा अर्थात कितने बजे, कब, कदा अर्थात कब, कह अर्थात कौन। आपने जब प्रश्न किया था कह समयः। हाँ अच्छा ओके, क्या ठीक है प्रश्न। हाँ क्या समय हुआ, क्या समय हुआ, कौन सा समय हुआ, उसके लिए क्या भी अर्थ होता है कह का, इसके बारे में आगे थोड़ी चर्चा करेंगे। सुखिनः सर्वे सन्तु निरामया सर्वे भद्राणि पश्यन्तु।